श्रीपति श्रीनिधि श्रीमान् मापति प्रतिराजः वृन्दपतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो राम चञ्चलाश्चरुलोचनः रामायण शरीरोऽयं रामी राम श्रियपतिः सर्वरः सर्वरी सर्वः सर्वत्र शुभदायकः राधा राधयिता राधि राधा चित्त प्रमोदकः राधारति सुखोपेतो राधा मोहन तत्परः राधावशीकरो राधा हृदयाम्बुज षट्पदः राधालिङ्गन सम्मोहो राधानर्तन कौतुकः राधा सञ्जात सम्प्रीतो राधा काम फलप्रदः वृन्दपतिः कोशनिधिः कोकशोक विनाशकः चन्द्रपतिश्चन्द्रपति